ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेशवर्यै नमः।
ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः।
ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः।
ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः। ॐ ऐं ह्रीं क्लीं श्रीकालरात्रि सर्ववंशं कुरु वीर्य देहि देहि गणेश्वर्यै नमः।